संसारसारं भुजगेन्द्रहारं सदा
पुष्पैः देवताभिवन्दनम् आराधिक्यनिवेदनम् आराधिक्यग्रहणम् हस्तौ प्रक्षाल्य मन्त्रपुष्पाञ्जलिः वाचतनेन आयुर्यामयं तदेवास्तानि धर्माणि प्रथमान्यासन्नादे अनागं महिमानः सचन्तपूर्वे साध्याः सन्ति देवाः राजाधिराजाय प्रसय्यसायिने नमो वयं वै श्रवणाय कुर्महे समे कामाय मह्यं कामेश्वरो वै श्रवणो ददातु वेदाय वै श्रवणाय महाराजाय नमः ॐ संबाहुभ्यां धमति संपदत्वे यावा भूमि जनयन् देव एकः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् सुगन्धपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्तव्याणां परमेश्वर सांगाय सपरिवाराय साराय शक्तिकाय सवाहनाय भगवते सांब सदाशिवाय नमः मंत्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तो प्रदक्षिणां पदे पदे नमः सर्वैकार्थाय जगदाधारे तवे साष्टाङ्गोऽयं प्रणामस्ते प्रयत्नेन मया कृतः वन्दे देवमुमापतिं सद्गुरुं वन्दे जगत्कारणं वन्दे पण्डगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं हरचरणकृतं वा कायं कर्मजं वा श्रवणनयनं वा मानसं वा पराधं वेदं वा सर्वमेतत्क्षमस्व जय जय करुणाब्धे श्रीमहावीर शम्भो मृत्युञ्जय महादेव धारि मां शरणागतं जन्ममृत्युजरा व्याधि पीडितं कर्मबन्धनैः शिवतत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशो